नमस्ते स्वागतम् अत्र भवदां भवदां वार्ता संस्कृत कार्यक्रमे अस्मिन् इयमत्र नीदु आदौ प्रमुख वार्ताः तद्देश निर्वाचनस्य प्रथमकट्ट मतदानस्य प्रचारणं श्वः समापयिष्यति पिणराई विना वामदलस्य प्रचारणम् अनुवर्तते मुख्यमंत्री कुत्र इति के सुरेन्द्रः अवोचन् नगरसभायां भाजादलस्य पराजयितुं मौसलधर्म मौलिकवादिनः परिश्रमं कुर्वन्ति इति आरोपः वर्तते मुल्लप्पळ्ळिं परित्यज्य यूडीएफ दलीयः सख्यं न आवश्यकम् इति उम्मन्चाण्डि तदा मुल्लप्पळ्ळिः च सूचितवन्तः पिणरायिं विरुध्य हसनः क्रियात्मकतया विचिन्त्य समारोहं प्रत्याहरणं करणीयमिति केन्द्र कृषिमन्त्री कर्षक वरिष्ठैः साकं मेलनं भवति प्रधानमन्त्री वर्यस्य वसत्यां उन्नतस्तर मेलनं संप्रवृत्तम् तमिलनाडे प्राविष्टिर्हेतुना विनष्टानि अभवन् वृष्टिकारणेन नवदश जनाः मृत्युमुपगताः पञ्चशताधिक गृहाणि विनष्टानि अभवन् त्रयलक्षाधिकाः जनाः सुरक्षितकेन्द्रं प्रति नीतवन्तः केरलाय समाश्वासं जाग्रतानिर्देशः अनुवर्तते अरबिसमहासमुद्रे अन्तरिक्षव्यतियानं भवति वार्ताः विस्तरेण अद्य विश्व मृद्दिनं मृत्तिकायाः संरक्षणं करणीयं तथा मृत्तिकायाः जैववैविधतायाः परिपालनं करणीयम् इत्यपि सन्देशं प्रदत्त्वा भवति वर्षस्य अस्य संयुक्तराज्यसैनैतिकसभायाः मृत्तिकादिनाचरणं मृत्तिकायाः प्रमुखतायां श्रद्धा केन्द्रीकरणार्थं तथा विभवानां सुस्थिरपरिपालनमेव लक्ष्यम् बुरैवी प्रचण्डवादस्य आशङ्का न आवश्यकी परन्तु केरलराज्ये महती वृष्टिः तदा अतिशक्तवायुप्रवाहस्य साध्यता भविष्यति इति वातावरण निरीक्षण केन्द्रेण सूचितम् अरबी महासमुद्रे अन्तरिक्षव्यतियानं भवति अतः राज्ये प्रावृषः भविष्यति उदप्लवप्रदेशेषु तदा तटप्रदेशेषु विद्यमानेभ्यः जनेभ्यः जाग्रता अवलम्बनीया इति आपत्कालप्रत्याहरणप्राधिकरणेन सूचितं मत्स्यकराः समुद्रं प्रति न गन्तव्यम् इत्यपि सूचना प्रदत्ता मानार् विक्षिप्तस्थाने अनुवर्तित अतितीव्रन्यूनप्रबलं द्वादशहोराधिकतया तीव्रन्यूनप्रबलरूपेण परिवर्तयति इति सूचना प्राप्ता इडुक्की मलप्पुरं जनपदयोः केसरजाग्रता सूचना प्रदत्ता तिरुवनन्तपुरं कोल्लम् आलप्पुष पत्तनन्तिट्ट कोट्टयम् इत्यादि जनपदेषु पीतजाग्रता सूचना प्राप्ता श्वः एर्णाकुलं जनपदे केसरजाग्रता सूचना ख्यापिता आशङ्कां परित्यज्य जाग्रता अवलम्बनीया इति सर्वकारेण सूचितम् प्रधानमंत्री नरेंद्र मोदी वर्याय प्रकटित साख्यं भवति हैदराबाद नगरसभा निर्वाचने परिदृष्टा इति भाजादल अध्यक्षः जेपी नड्डा अवोचत् विकासाय तदा सत्शासनस्य प्रतिफलमेव इदं सुविजयम् केसीआर सर्वकारः स्थानत्यागं करणीयम् इति तेलंगाना जनानां मतम् त्रयोविंशत्युत्तरद्विसहस्रतमे वर्षस्य नियमसभा निर्वाचनस्य फलमेव अधुना प्रतिफलति इत्यपि तेन भणितम् हैदराबादस्थ जनानां कृते तेन धन्यवादं समर्पितवान् उत्तर प्रदेश सब जगह भारतीय जनता पार्टी का कमल खिला है और अभी बिहार के चुनाव हुए उसमें भी कमल खिला है यह इस बात को बताता है कि भारत की जनता ने और हैदराबाद की जनता ने मोदी जी के विकासवाद पर मुहर लगाई है मैं हैदराबाद की जनता का धन्यवाद देता हूं भारते कोरोना रोगविमुक्त्यर्थानां गणनायां वर्धना जायते प्रगतदिने द्विचत्वारिंशत्सहस्रजनाः रोगविमुक्तिं प्राप्तवन्तः आहत्य 94.8% जनाः रोगविमुक्त्यर्कः अभवन् अनेन आहत्य कोरोना रोगबाधितानां संख्या 96 लक्षं सञ्जातं तदा मृत्युसंख्या तु 1.93% साकं न्यूनातिन्यूनं पर्यदृष्टा 4 लक्षजनाः विभिन्न आतुरालयेषु चिकित्सायां सन्ति केरलराज्ये आशङ्कां सृजय्य कोरोना अनुबाधा निर्वाचनानन्तरं रोगबाधितानां संख्या इतोपि वर्धयितुं साध्यता भविष्यति अतः दूरपालनं कृत्वा प्रचारणं करणीयमिति आवश्यमुन्नीय स्वास्थ्यविभागाय तदा निर्वाचन आयोगस्य कृते अपि निर्देशः प्रदत्तः समयेऽस्मिन् जनाः कोरोना नियन्त्रणानि न पालनीयम् अतः आरक्षकेभ्यः सुरक्षाकार्यक्रमाणि सज्जीकरिष्यन्ति प्रगतदिने 5,000+ जनेभ्यः रोगबाधा स्थिरीकृता तदा मृत्युङ्गतानां संख्या तु 28 अभवन् एवं 60,000+5,00,000 रोगविमुक्तिं प्राप्तवन्तः वार्ता संस्कृतमत्र सम्बध्यते साम्प्रतं तद्देश निर्वाचनानुबन्ध्य परिचर्चा पश्यामः शुभं भूयात्